ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति च निर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम्। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्वरप्रकरणे समासस्वरप्रकरणम् इति अवान्तरप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 19 पाठः गतपाठः प्रवृत्तः। अस्मिन् 19 पाठे तत्र सर्वादौ वयं विगतपाठे आरब्धस्य शीतेर्नित्या बहुव्रीहावभसत् इत्येतस्य सूत्रस्य उदाहरणं दृष्टवन्तः। उदाहरणद्वयम् आदौ दृष्टवन्तः, शितिपादः शित्यंसः इति। अत्र तदेव उत्तरपदप्रकृतिस्वरता अस्माभिः दृष्टा। ततः पादशब्दः वृषादित्वादाद्युदात्तः, अंशशब्दः प्रत्ययस्य नित्वात् आद्युदात्तः इति तत्र अनुषङ्गः भवति, नाम आद्युदात्तत्वस्य। ततः शितेः किं दर्शनीयपादः, शिति एतस्मात् शब्दात् परतः पादशब्दः अत्र नास्ति। अभसत् किं शितिपादः, शितिराद्युदात्तः, पूर्वपदप्रकृतिस्वरापवादो यंयोगः, एवं खलु। बहुरीहौ प्रभृत्या पूर्वपदम् इत्यस्यायमपवादः भवति इत्युक्तम्। तदनन्तरं गतिकारकोपपदात् कृत् इति अग्रिमं सूत्रम् अस्माभिः पठितम्। अस्य सूत्रस्य उदाहरणं दृष्टं। येभ्यः नाम गत्यादिभ्यः कृदन्तं प्रकृतिस्वरं स्यात् तत्पुरुषे। प्रकारकः प्रहरणं शोणाधृष्णोर्वाहसा इद्मप्रव्रश्चनः, इमानि तत्र गतिसंज्ञकात् परतः अपि च कारकात् परतः कृदन्तस्य प्रकृतिस्वरत्वस्य उदाहरणानि दृष्टानि। ततः उपपदात् उच्चैः कारम् ईषत्करः इति उच्चैस् ईषत् इति उपपदद्वयात् परतः तत्र एतदुदाहरणद्वयं पठितं। ततः गतीति किं देवस्य कारकः, शेषलक्षणा षष्ठी, कृतग्रहणं स्पष्टार्थं, समीचीनम् इति। तत्र कृतग्रहणं स्पष्टार्थम् इत्यत्र महान् विचारः प्रवृत्तः। देवस्य कारकः इति प्रथमे अत्र प्रत्युदाहरणे देवस्य इति तत्र गतित्वं न भजते, कारकत्वं न भजते, उपपदत्वं चापि न भजते इति कृत्वा तत्र उत्तरपदप्रकृतिस्वरः न भवति इति भावः। ततश्च कृतग्रहणं स्पष्टार्थं न क्रियते चेदपि तत्र इष्टलाभः भवत्येव इत्युक्तम्। अपि च उक्तं प्रपचति तराम् इत्यत्र तरवाद्यन्तेन समासे कृते आम्, तत्र सति शिष्टत्वाद् आम् स्वरो भवतीत्येके। प्रपचति देश्यार्थं तु कृतग्रहणम् इत्यन्ये इति। कृतग्रहणं स्पष्टार्थम् इति वस्तुतः ग्रन्थकारस्य मतं। तदनन्तरं तत्र अन्येषामपि मतभेदं पुरस्कृत्य सः मूले यं विषयम् उपस्थापितवान् तस्य व्याख्यायाम् अस्माभिः विस्तरेण स्पष्टीकरणं प्राप्तं। समीचीनं। ततः अस्माभिः उभे वनस्पत्यादिषु युगपत् इति एतत् सूत्रं पठ्यमानञ्च अस्ति। येषु नाम वनस्पत्यादिः कश्चन गणः वर्तते। तद्गणे पठितेषु शब्देषु पूर्वोत्तरपदे युगपत्प्रकृत्या पूर्वोत्तरपदयोः युगपत् प्रकृतिभावः भवति इति सूत्रस्य अर्थः अस्माभिः दृष्टः। तत्र उदाहरणमपि दृष्टं। वनस्पतिं तत्र वन अपि च पति एतद् शब्दद्वयमपि आद्युदात्तभूतं
ततः आम् अनयोः आद्युदात्तयोः तत्र प्रकृतिभावः युगपत् भवति, ततः शेषनिघातः च दृष्टः इति। ततः गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। उभे वनस्पतिमिति वनशब्दो न विषयस्यानिसन्तस्य इत्याद्युदात्तः पतिशब्दोऽपि पातेर्डतिः इति डतिप्रत्ययान्तः प्रत्ययस्वरेण अर्थात् आद्युदात्तः पारस्करादित्वात् सुटु इति एतावत्पर्यन्तं व्याख्याभागं च वयं गते पाठे पठितवन्तः। अयं 19 पाठः समासस्वरप्रकरणस्य अस्माकं क्रमे प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे 20तमः पाठः अथवा 20 पाठः समासस्वरप्रकरणस्यास्य आरब्धो भवति। तत्र अग्रिमम् उदाहरणम् उभे वनस्पत्यादिषु युगपतित्येतस्य सूत्रस्य द्रष्टव्यं वर्तते। बृहस्पतिं यः इत्यस्ति। व्याख्याता कथयति वर्तमाने पृषन्महत् इति अतिप्रत्ययान्तत्वात् अन्तोदात्तः अत्राप्युदात्तः अन्तोदात्तः अपि अत्राद्युदात्तः निपात्यते। मूले एव पङ्क्तिः अस्ति खलु, किं बृहच्छब्दोऽत्राद्युदात्तो निपात्यते। कथयति तद्बृहतोः करपत्योः इति सुट्तलोपौ, एवं खलु। तद्बृहत्योः करपत्योः इति पूर्वं पठितं खलु। अतः एतेन सुडागमः भवति। पति इत्येतस्य बृहत्यस्य च तकारस्य लोपः भवति, बृहस्पति इति भवति। अतः प्रकृते तद् बवर्णात् परतः यः ऋवर्णः सः पकारात् परतः च यः अकारः, यतः प्रतिशब्दः तु आद्युदात्तः एव इति गते उदाहरणे एव अस्माभिः चर्चितं खलु। अतः तत्र बृहस्पति इत्यत्र पूर्वोत्तरपदयोः आद्युदात्तता भवति। ततः अनुदात्तं पदमेकवर्गम् इत्यनेन शेषनिघाते सति बृहस्पतिं यः इति तत्र सिद्ध्यति। नाम स्वरव्यवस्था अत्र इत्थं भवति इति भावः। ततः अग्रिमम् उदाहरणं पश्यामः। व्याख्याता तत्र शारङ्गरवादित्वादाद्युदात्त इति मूले द्रष्टव्यम्। उदाहरणं किमस्ति? हर्षया शचीपतिं। ततः उक्तं खलु शारङ्गरवादित्वादाद्युदात्तः शचीशब्दः, शचीशब्दः आद्युदात्तः भवति। शचीभिर्न इति दर्शनात् तथा आद्युदात्तता अस्य दृश्यते प्रयोगे। अतः तत्र शारङ्गरवादिगणे आद्युदात्ततया अस्य पाठः क्रियते इति भावः। व्याख्याता कथयति शारङ्गरवादित्वादित्वात् इत्येव वक्तव्यं खलु। अतः सकृत् नाम तत्र द्विरुक्तिः जाता वर्तते। शारङ्गरवादित्वात् ङीनीकृते ङीन् भवति खलु। अतः इत्यादिर्नित्यं सम्यक् ङीनीकृते ङित्वात् आद्युदात्तत्वम् इत्यर्थः। सम्यक्। शचीपतिरिति एते षष्ठीसमासाः शच्याः पतिः शचिपतिः, अतः तं शचिपतिम् एवं खलु, शचीपतिम् एवं खलु। अतः प्रकृते तदेव समासान्तोदात्तता प्राप्ता भवति, अथवा प्रकारान्तरेण अन्यः स्वरः अपि यदि प्राप्तः स्यात् तस्य शेषनिघातः न भवति। परन्तु प्रकृते उभयत्र युगपत् प्रकृतिभावः प्रकृतिस्वरः भवति। शकारात् परतः अकारः, पकारात् परतः च अकारः अत्र प्रकृतिभावं प्राप्नोति। ततः अत्र किम् इत्युच्यते, शेषनिघातः अनुदात्तं पदमेकवर्जम् उदात्तादनुदात्तस्य स्वरितः इति तु न भवेत् प्रायः, यतः नोदात्तोदयमनोदात्तस्वरितगार्ग्यकाश्यपगालवानाम् इत्यादीनाम् अत्र इति निषेधस्य अत्रापि प्रवृत्तिः द्रष्टव्या। नोदात्तस्वरितोदयमगार्ग्यकाश्यपगालवानाम् एवं खलु सूत्रम्। ततः शची इत्यत्र नोदात्तो इत्यादि निषेधः, पति इत्यत्र तु अस्ति अवसरः। अतः तत्र तु
उदात्तादनुदात्तस्य स्वरितः इति अस्ति अवसरः, एवं खलु इति विशेषः। ततः अग्रे पश्यामः किमस्ति उदाहरणं। शचीपतिरिति एते षष्ठी। अस्तु, व्याख्यातः तदुक्तं तनूनपादिति। तत्र गणपाठः दृष्टः खलु अस्माभिः। गणपाठे तनूनपात् इति एव तत्र साक्षात् अस्माभिः दृष्टं, नाम पदं दृष्टं, एवं खलु। तनूनपात् इति प्रायः शब्दद्वयमत्र वर्तते। तन्वाः नपात् तनूनपात् इत्येवं विग्रहः अत्र भवति। व्याख्यातः कथयति कृषिचमितनिधनिसर्जिखर्जिभ्य ऊः इति ऊप्रत्ययान्तत्वात् अन्तोदात्तोऽपि तनूशब्दः अत्र आद्युदात्तः, एवं खलु। किमुच्यते इति ऊप्रत्ययान्तत्वात् अन्तोदात्तोऽपि तनूशब्दः अत्र आद्युदात्तः। नपातयेति इति नपात्, न बृहन्नपान् न वेदान इत्यादि सूत्रं पठितं खलु पूर्वम्। इति सूत्रे आद्युदात्तो नपात् शब्दः निपात्यते। तन्वाः नपात् इति विग्रहः। सम्यक्। अतः तकारात् परतः विद्यमानः अकारः, नकाराच्च परतः विद्यमानः अत्र अकारः यः वर्तते, एवं खलु। तयोः उदात्तत्वं भवति। प्रकृति स च प्रकृत्या तिष्ठति। ततः अनुदात्तं पदमेकवचनेन शेषनिघातः भवति। ततः तनु इत्यत्र नाम उदात्तादनुदात्तस्य स्वरितः इति न भवति। नोदात्तस्वरितो दैमगार्ग्यकाश्यपगालवानाम् इत्यस्य प्रवृत्त्या। नपा इत्यत्र तु शक्यः, एवं खलु। अग्रिमम् उदाहरणं पश्यामः। नराशंसमिति मूले नराशंसं वाजिनम् इत्यस्ति। नराः एनं शंसन्ति इत्यर्थः। नृनये ऋदोरप् नाम अत्र नरशब्दस्य व्युत्पत्तिं कथयति। शंसेः कर्मणि घञ्, नरशब्दे अप् प्रत्ययः, शंस इत्यत्र घञ् प्रत्ययः, अतः अथवा नर उपपदत्वात् शंसधातोः घञ् सति अत्र आद्युदात्तता एव भवति इति भावः। कथयति घञ् द्वावप्याद्युदात्तौ, नाम इमौ द्वौ अपि आद्युदात्तौ भवतः इति भावः। सम्यक्। अन्येषामपि इति दीर्घः। नर इत्यत्र रेफातपरतः यः अकारः तस्य अन्येषामपि दृश्यते इत्यनेन दीर्घो भवति इति भावः। अतः नकारात् परतः अकारः, शकारात् परतः च अच् यः वर्तते सः प्रकृते उदात्तः भवति। ततः शेषनिघातः भवति। सम्यक्। अतः शेषनिघातानन्तरं यथा यथमत्र उदात्तादनुदात्तस्य स्वरितः अथवा यदि नोदात्तस्वरितोदयमगार्ग्यकाश्यपबालानाम् इति अस्ति तर्हि तु तस्य निषेधस्य प्रवृत्तिः अपि यथा यथं यथोचितं ज्ञेयम्। अस्तु, ततः अग्रिमम् उदाहरणं भवति। मूले उक्तवान् खलु नराशंसं वाजिनं निपातनात् दीर्घः। सः तु निपातनात् दीर्घः इति कथयति। व्याख्यात्रा तु अन्येषामपि दीर्घः इत्युक्तम्। अतः उभयतापि वस्तुतः स्वीकर्तुं शक्यते इति अहं चिन्तयामि। यत् अन्येषां नाम केषां प्रयोगदर्शनादेव खलु। ततः गणपाठे अपि शब्दः पठितः वर्तते एव, नाम समस्तपदत्वेन नराशंस इति पठितमेव अस्ति। अतः गणपाठे वा निपातनात् प्रकृते दीर्घः वक्तुं शक्यः इति चिन्तयामि। अतः उभयोः ग्रहणे कामचारः भवितुम् अर्हति। शुनश्शेपं पूर्वं पठितं खलु इदं। शुनैव शेपोऽस्य अस्ति इति विग्रहः। शेपपुच्छलाङ्गुलेषु शुनः संज्ञायामित्यलुकु, नाम शुनः इति षष्ठ्याः अलुक् भवति। श्वन् शब्दः प्रातिपदिकस्वरेण, शेपशब्दः स्वाङ्गशिटामदन्तानाम् इत्याद्युदात्तौ, नाम एतौ उभौ अपि आद्युदात्तौ भवतः। तर्हि श्वन् इत्यत्र विद्यमानः वकारात् परतः शुनः इत्यत्र विद्यमानः शकारात् परतः उकारः, शेप् इत्यत्र विद्यमानः शकारात् परतः एकारः। एतौ उभौ अपि अत्र उदात्तभूतौ अवगन्तव्यौ उभयवनस्पत्यादिषु इत्यनेन पूर्वोत्तरपादप्रकृतिस्वरविधानं भवति। सम्यक्। ततः स्वरितादिविधानं यथा पूर्वं। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना वयं पठामः। तत्र सूत्रं भवति।
देवताद्वन्द्वे च इति। देवताद्वन्द्वे इति सप्तमी विभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। देवतानां द्वन्द्वः देवताद्वन्द्वः तस्मिन् देवताद्वन्द्वे षष्ठी तत्पुरुषः अत्र भवति। तत्र उभे वनस्पत्यादिषु युगपत् ततः उभे युगपत् इति अनुवर्तते। प्रकृत्या भगालम् इत्यतः प्रकृत्या इति च अनुवर्तते। सम्यक्। ततः सूत्रार्थः द्रष्टव्यः। तत्र कथयति उभे युगपत् प्रकृत्यास्तः शेषपूर्णेन सूत्रार्थः उक्तः वर्तते। अर्थात् देवतावाचकाः ये सन्ति शब्दाः तेषां द्वन्द्वे पूर्वोत्तरपदप्रकृतिस्वरः भवति। उभयत्र प्रकृतिस्वरः नाम पूर्वोत्तरपदप्रकृतिस्वरः भवति इति भावः। सम्यक्। ततः उदाह्रियते आय इन्द्रावरुणम् इति अस्ति। इन्द्रावरुणाविति व्याख्याता कथयति। इन्द्रावरुणाविति इन्द्रशब्दः रुद्रेन्द्राग्र इति रगन्तः, वरुणशब्दः वृदा कृवृदारिभ्य उनन् इत्युनन्नन्तः, उभौ आद्युदात्तौ उभयोः आद्युदात्तता भवति। वस्तुतः तत्र एकः परिष्कारः कर्तव्यः। रगन्तः इति न, रन्नन्तः अस्ति। अतः सः दोषः ऋज्रेन्द्र इत्यादिना रन् इति प्रत्ययः विधीयते, न तु रक् इति अत्र स्मर्तव्यं। समीचीनं। कथयति उभौ आद्युदात्तौ नाम इन्द्र इति शब्दोऽपि वरुण इति शब्दोऽपि देवताद्वन्द्वे च इति पूर्वपदस्यानं च पूर्वं पठितमस्ति अस्माभिः। देवताद्वन्द्वे च एतद् असकृत् अष्टाध्याय्यां सूत्रं पठितं। स्थलानुरोधेन तत्र अर्थभेदः भवति। सम्यक्। तर्हि किम् इकारः यः अस्ति सः इन्द्रशब्दस्य इकारः, वरुणशब्दस्य च वकारोत्तरवर्ती अकारः। अनयोः उदात्तः यः स्वरः सः प्रकृत्या तिष्ठति। ततः अनुदात्तं पदमेकवर्जम् इत्यनेन तत्र नाम शेषनिघातः भवति। ततः स्वरितादिविधानं पूर्वदेव नाम उदात्तादनुदात्तस्य स्वरितः इति यथा यथं पूर्ववत् प्रवर्तते। ततः इन्द्रा बृहस्पति वयम् इति अग्रिमम् उदाहरणं व्याख्याता कथयति। इन्द्रा बृहस्पति इति बृहस्पतिशब्दे वाचस्पत्यादिवत् द्वौ आद्युदात्तौ। सम्यक्। तेन इन्द्रबृहस्पति इत्यत्र त्रयः आद्युदात्ताः। सम्यक्। बृहस्पतिशब्दस्य वस्तुतः बृहस्पतिशब्दस्य उभयोः आद्युदात्तता तु उभे वनस्पत्यादिषु युगपत् इत्यनेनैव भवति। प्रकृते इन्द्र अपि च बृहस्पति इत्यत्र उभयत्रापि तत्र यः प्रकृत्या स्वरः तिष्ठति नाम ये उदात्ताः स्वराः वर्तन्ते ते प्रकृत्या तिष्ठन्ति इति भावः। आहत्य सर्वस्मिन्नपि पदे नाम अत्र त्रयाणां पदानां समासः अन्ततः भवति खलु। इन्द्र बृहत् पस्पति इति एवं खलु। अतः सर्वत्रापि अत्र प्रकृतिस्वरः तिष्ठति इति भावः। सम्यक्। यद्यपि द्वन्द्वस्तु द्वयोः एव इन्द्र इत्येतस्य बृहस्पति इत्येतस्य, परन्तु बृहस्पति इत्यत्रापि पदद्वयमस्ति इति कृत्वा आहत्य त्रीणि पदानि अत्र भवन्ति। सम्यक्। द्वन्द्वघटकपदानि तु पदे तु द्वे एव। अग्रे गच्छति देवताद्वन्द्वे किं प्लक्षण्यग्रोधौ इत्यस्ति। प्रकृते देवतावाचिनां शब्दानां द्वन्द्वः नास्ति। सम्यक्। अतः प्रकृते तत्र उभयपदप्रकृतिस्वरता न भवति, परन्तु समासस्य इति अन्तोदात्ततैव भवति इति भावः। समीचीनं। ततः अग्रिमं प्रत्युदाहरणं द्वन्द्वे किम् अग्निष्टोमः। अग्नेः स्तुतस्तोमसोमाः इति षत्वम्। अत्र द्वन्द्वः नास्ति। अग्नेः स्तोमः अग्निष्टोमः
अतः प्रकृते पूर्वपदप्रकृतिस्वरः नाम उभयपदप्रकृतिस्वरः न भवति, परन्तु अन्तोदात्तस्वरः समासाः इत्यनेन अन्तोदात्तस्वर एव भवति इति भावः। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीम् अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते। व्याख्याता अग्रिमसूत्रस्य उदाहरणादारभ्य चर्चां कुर्वन् अस्ति। वयं तावत् अत्र सूत्रात् आरम्भं कुर्मः। मूले सूत्रं भवति नोदात्तपदे नुदात्तादावपृथिवी विरुद्रपूषमन्थिषु। क्षन्तव्यः, पुनः वदामि। नोत्तरपदे नुदात्तादावपृथिवी रुद्रपूषमन्थिषु। पुनः सकृदुच्चारयामि। नोदात्तपदे नुदात्तादावपृथिवी रुद्रपूषमन्थिषु इति सूत्रं भवति। सूत्रस्य पदच्छेदः द्रष्टव्यः। न इति अव्ययपदं भवति। ततः पृथ्वी रुद्रपूषमन्थिनो न तथा न। पुनः वदामि। प्रथमं पदं तु न इति अस्ति खलु, अव्ययभूतं। द्वितीयं पदम् उत्तरपदे सप्तमीविभक्तेः एकवचनान्तं भवति। ततः अनुदात्तादौ इत्यपि सप्तमीविभक्तेः एकवचनं भवति। अपृथिवी रुद्रपूषमन्थिषु, अपृथिवी रुद्रपूषमन्थिषु इति सप्तमीविभक्तेः बहुवचनान्तमिदं पदं भवति। समीचीनं। समासविचारं पश्यामः। उत्तरपदे, उत्तरं चैतत् पदं च उत्तरपदं, तस्मिन् उत्तरपदे क्रमधारयः। सम्यक्। ततः अनुदात्तादौ, अनुदात्तः आदौ यस्य सः अनुदात्तादिः, तस्मिन् अनुदात्तादौ बहुव्रीहिः भवति। समासः अत्र। सम्यक्। अपृथिवी रुद्रपूषमन्थिषु इति खलु। पृथ्वी च रुद्रश्च पूषा च मन्थी च। पृथ्वी रुद्रपूषमन्थिनः इति तत्र इतरेतरयोगद्वन्द्वः। ततः न पृथ्वी रुद्रपूषमन्थिनः, अपृथ्वी रुद्रपूषमन्थिनः तेषु अपृथ्वी रुद्रपूषमन्थिषु इत्येवम् इतरेतरयोगद्वन्द्वगर्भनयतत्पुरुषसमासः अस्मिन् पदे भवति। समीचीनं। ततः किं किम् अत्र अनुवर्तते इति चेत् देवताद्वन्द्वे च इत्यतः देवताद्वन्द्वे इति। उभे वनस्पत्यादिषु युगपत् इत्यतः उभे युगपत् इति अनुवर्तते। प्रकृत्या भगालम् इत्यतः प्रकृत्या इति च अनुवर्तते। सम्यक्। सूत्रस्य अर्थः द्रष्टव्यः। मूले कथयति पृथिव्यादिवर्जिते अनुदात्तौ उत्तरपदे प्रागुक्तं न, नाम देवताद्वन्द्वे च इत्यनेन यदुक्तं तन्न। सम्यक्। देवतावाचकः देवतावाचिनां वाचकानां शब्दानां द्वन्द्वसमासः अपेक्षितः भवति। आदिः अच् अनुदात्तः भवेत्। किमुक्तं पृथिव्यादिवर्जिते अनुदात्तादौ उत्तरपदे। तर्हि परतः उत्तरपदं तादृशं भवेत् यस्य आदिः अच् अनुदात्तः भवेत्। अपि च तद् उत्तरपदं पृथ्वी रुद्रपूषन् मन्थिन् एतादृशं न स्यात्। सम्यक्। तादृशपूर्वोत्तरपदयोः नाम तादृशद्वन्द्वस्य यत्र इमानि निमित्तानि यत्र सर्वाणि परिगणितानि, पूर्वोत्तरपदयोः युगपत्प्रकृतिभावः न भवति, प्रकृतिस्वरः न भवति इति भावः। समीचीनम्। अतः तत्र इति सूत्रस्य अर्थः। अधुना उदाहरणानि पश्यामः। तत्र इन्द्राग्निभ्यां कं वृषणः इत्यस्ति। इन्द्राग्निभ्याम् इति कथयति। अग्निशब्दः अङ्गेर्निर्नलोपश्च इति निप्रत्ययान्तोदात्तः। निप्रत्ययान्तोदात्तः नाम अन्तोदात्तता अङ्गी अग्नि इति शब्दस्य भवति इति भावः। सम्यक्। पूर्वपदम् अस्ति खलु, अत्र इन्द्रशब्दः यः वर्तते सः वस्तुतः रन् प्रत्ययान्तत्वात् तद् ऋजेन्द्राग्रवज्रित्या सूत्रात् रन् प्रत्ययान्तता तस्य वर्तते। इन्नित्यादिनित्यम् इत्यनेन आद्युदात्तता तस्य वर्तते।
अग्निशब्दः अन्तोदात्तभूतः वर्तते। अतः देवताद्वन्द्वे च इत्यनेन उभयत्र नाम उभयप्रकृतिस्वरः प्राप्तः, परन्तु नोदात्तपदेऽनुदात्ता एतदेव प्रकृते सूत्रं पठ्यमानं वर्तते। नोत्तरपदेऽनुदात्तादाव पृथिवी रुद्र पूषमन्थिषु इत्यनेन सूत्रेण निषेधो भवति। फलतः प्रकृते समासान्तोदात्तस्वर एव भवति। सम्यक्। ततः अनुदात्तं पदमेकवर्जमिति शेषनिघातः भवति इति भावः। इति वयं सूत्रस्य अपेक्षितानि निमित्तानि अपि अत्र द्रष्टुं शक्नुमः। देवताद्वन्द्ववाचकता अत्र वर्तते। परतः अग्निशब्दः यः वर्तते सः नाम अन्तोदात्तः शेषनिघातकारणात् आद्यनुदात्तश्च वर्तते। सम्यक् उक्तं खलु। अनुदात्तादौ उत्तरपदे इत्युक्तं खलु। पृथिव्यादिवर्जिते पृथिव्यादिवर्जितश्च अयं शब्दः वर्तते इति कृत्वा प्रकृते तत्र उभयपदप्रकृतिस्वरः न भवति, अपि तु तत्र समासान्तस्वर एव भवति इति भावः। एवं खलु इति चिन्तयामः। ततः पृथिवीत्यन्तोदात्त इति मूले कोक्तम्। अस्तु, ततः पूर्वं मूले प्रत्युदाहरणचर्चा या क्रियमाणा वर्तते तामादौ पश्यामः। अपृथिवीत्यादौ किम् इति सम्यक्। द्या वा पृथिवी जनयन्। अपृथिव्यादौ किं नाम सूत्रे उक्तं खलु। सूत्रे प्रतिषेधः कृतः खलु। अतः द्या वा पृथिवी जनयन्। अत्र पृथ्वीशब्दः परतः वर्तते। देवताद्वन्द्ववाचकता च प्रकृते वर्तते। एवं खलु। कथयति व्याख्याता कथयति पृथिवी अन्तोदात्त इति ङी प्रत्ययान्तत्वात् इति भावः। कुतः? अनुदात्तौ सुप्पितौ। सम्यक्। अतः किमुक्तम्? आद्युदात्तौ द्या वा निपात्यते। आद्युदात्तः द्या वा निपात्यते। क्व निपात्यते इति द्रष्टव्यं। पृथिवी इति अन्तोदात्तः अनुदात्तौ सुप्पितौ इति यदि उच्येत तर्हि पृथिवीशब्दस्य अत्र नाम अन्तोदात्तता कथं भवति चेत् कथयति खलु व्याख्याता ङी प्रत्ययान्तत्वात्। अस्तु, ततः पूर्वं नाम आद्युदात्तो द्या वा निपात्यते। क्व इति चेत् दिवो द्या वा इत्यत्र आद्युदात्ततया अयं शब्दः निपात्यते इति भावः। वस्तुतः अस्तु, द्या वा शब्दः आद्युदात्तः इति तु सत्यं। पृथिवी इति अन्तोदात्तः इति खलु उच्यते। ङीपिति प्रत्यये सति नाम ङीपिति प्रत्ययः यः अस्ति तस्य अनुदात्तधर्मः खलु। यः पृथिवी इति शब्दः अस्ति सः तु तत्र अन्तोदात्ततामेव भजते खलु। परन्तु ङी प्रत्ययान्तत्वादिति यद् व्याख्यात्र उक्तं तत् कथं? ङी प्रत्ययान्तत्वात् तु आं सत्यं अनुदात्तौ सुप्पितौ नाम पित् प्रत्ययः अनुदात्तः भवति। तदतिरिक्तः तु उदात्तः एव इति चिन्तयामि। अतः एव अन्तोदात्तता लभ्येत खलु। यदि ङीप् सहितस्य पृथ्वीशब्दस्य ग्रहणं क्रियेत तर्हि तु प्रत्ययगतः अनुदात्तधर्मः शब्दस्य अन्ते स्यात् खलु इति अत्र विचारयामि। भवतु नाम तेन किं? तेन प्रकृते तदेव नाम निषेधः नाम अयं निषेधः न प्रवर्तते खलु। नोदात् तत्र अपृथ्वीरुद्रपूषमन्थिषु इति। तर्हि अयं निषेधः यदि न प्रवृत्तः तर्हि प्रकृते उभयप्रकृतिस्वरः एव भवति। उभयवनस्पत्यादिषु इति न देवताद्वन्द्वे च इत्यनेन उभयप्रकृतिस्वरः एव भवति। अतः द्या इत्यस्य यः आकारः अस्ति सः, पृथिवी इत्यस्य च यः ईकारः वर्तते सः उदात्तः अत्र तथैव तिष्ठति। ततः शेषनिघातः अनुदात्तं पदमेकवर्जम् इति भवति। ततः उदात्तादनुदात्तस्य स्वरितः इत्यनेन वा इत्यत्र विद्यमानस्य आकारस्य स्वरितविधानमपि अत्र अवगन्तव्यं। सम्यक् इत्यस्ति। सोम रुद्रौ तदेव नाम यः प्रतिषेधः सूत्रे अपि उक्तः अवान्तरप्रतिषेधः। सूत्रेण तु देवताद्वन्द्वे च इत्यस्य निषेधः उच्यमानः एव अस्ति, परन्तु निषेधस्य अपि निषेधः फलितः भवति अपृथ्वीरुद्रपूषमन्थिषु इति उक्ते सति। समीचीनं। ततः सोमारुद्राविति इत्यस्ति। तर्हि तत्र
कथं विग्रहः क्रियते नाम तदेव सोम रुद्र इत्यनयोः तदेव द्वन्द्वः प्रकृते वर्तते. कथयति अर्तिस्तु सुः सृद्धि तिमन्नन्तत्वात् आद्युदात्तः सोमशब्दः भीति तिमन् समग्रं सूत्रं कथम् अर्तिस्तु सुहृदृक्षि क्षुभाया वापदि यक्षिनिभ्यो मन् प्रत्ययः भवति. इति मन्नन्तत्वात् एवं पाठः कर्तव्यः. इति मन्नन्तत्वात् आद्युदात्तः. सम्यक्. कः आद्युदात्तः सोमशब्दः. तर्हि ततः अग्रे वर्तते रुद्रशब्दः. कथयति रोदेर्णिलुक्च इति रगन्तो रुद्रशब्दः. रक् कित् अतः कितः इत्यनेन अन्तोदात्तता रुद्रशब्दस्य सिद्धा भवति. अतः प्रकृते तदेव नाम देवताद्वन्द्वे च इत्यस्य प्रवृत्तिः भवत्येव. नोत्तरपदे इत्यादि निषेधस्य प्रवृत्तिर्न भवति. अपृथ्वी रुद्र इति निषेधपरिगणनात्. सम्यक्. इति अस्मिन् अस्ति विशेषः. अग्रे नाम निषेधपरके वाक्ये पदे निषेधपरके पदे अग्रिमः शब्दः कः पूषन् इति शब्दः पठितः. तत्र कथयति किम् इन्द्रापूषणम् इत्यस्ति. तत्र कथयति मूले पूषन् इति पूषा ष्वन्नुक्षन् पूषन् इति पूषा अन्तोदात्तः निपात्यते. नाम तस्मिन् सूत्रे उणादिसूत्रे पूषा इति शब्दः अन्तोदात्तः निपात्यते. सम्यक्. इन्द्रशब्दः तु रन्नन्तः आद्युदात्तः अस्ति एव. अतः प्रकृते देवताद्वन्द्वे च इत्यनेन पूर्वपदप्रकृतिस्वरः भवति. इन्द्र इत्यत्र विद्यमानः इकारः, पूषन् इत्यत्र विद्यमानः षकारोत्तरवर्ती अकारः प्रकृतिस्वरतां भजते. ततः अनुदात्तं पदमेकवर्जमित्यनेन शेषनिघातः भवति. अतः प्रकृते एवं व्यवस्था ज्ञेया. अपि च णौ इति अस्ति खलु, सः तत्र औकारः यः वर्तते तस्य अनुदात्तौ सुप्पितौ सुप् अस्ति सः, अतः अनुदात्तत्वं भवति. एवं खलु. अपि च उदात्तात् परतः तस्य स्थितिः वर्तते. अतः उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानं तत्र भवति इति भावः. पूषन् मन्थि इति अस्ति खलु अग्रे मन्थिन्. तत्र उदाहरणं किं शुक्रामन्थिनौ. कथयति मन्थिन् इन्नन्तत्वात् मन्थिन्निन्नन्तत्वात्. उभयत्रापि गमो ह्रस्वादजिगमो नित्यम् इति गमुट् अस्ति खलु. अतः पठितुं सम्यक् भवति युगपत् पठनीयं चेत्. मन्थिन्निन्नन्तत्वात् अन्तोदात्तः. एवं खलु. मन्थिन् इन्नन्तत्वात् इन् इति प्रत्ययः खलु. नाम इन् इति प्रत्ययः खलु. अतः प्रत्ययस्वरः भवति. प्रत्ययः परश्च आद्युदात्तश्च. अतः इन् इति एतस्य इन् इति उदात्तः भवति इति कृत्वा शब्दः अत्र अन्तोदात्ततां भजते इति भावः. सम्यक्. अतः प्रकृतेपि तदेव देवताद्वन्द्वे च इत्यनेन उभयपदप्रकृतिस्वरः भवति. नोत्तरपदेऽनुदात्तादौ इत्यादि निषेधः तु न प्रवर्तते. अपृथ्वी रुद्रपूषमन्थिषु इति निषेधे निषेधवशात्. अतः तत्र किम् अस्ति नाम शुक्रामन्थिन इति. एवं खलु. तर्हि शुक्रशब्दः कीदृशः तद्विषये नोक्तं. शुक्र इति शौचे इत्यस्मात् धातोः रन् प्रत्ययान्तः वर्तते. तदेव ऋज्रेन्द्र इति कृत्वा नित्यादिनित्यमित्यनेन आद्युदात्तता भवति. अतः शुक्रामन्थिनौ इत्यत्र शुक्र इत्यत्र क्र इत्यत्र विद्यमानः आकारः, मन्थिन् इत्यन्थि इत्यत्र विद्यमानः च इकारः, अनयोः उदात्तता भवति. ततः अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः भवति. अपि च अत्रापि नौ इति अनुदात्तौ सुप्पितौ इत्यनेन अनुदात्ततां भजते इति कृत्वा उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानमपि अत्र ज्ञेयम्. समीचीनम्. इति एकैकशः दलकृत्यम् अत्र विचारितम्. अग्रे किं कथयति इति पश्यामः. व्याख्याता अग्रिमपङ्क्तिं प्रति इङ्गितं करोति. उत्तरपदग्रहणमित्यादि. सम्यक्. मूले पङ्क्तिं पश्यामः. उत्तरपदग्रहणम् अनुदात्तादौ इत्युत्तरपदविशेषणं यथा स्यात्
द्वन्द्वविशेषणं मा भूत्। नाम न उत्तरपदे, उत्तरपदे इति गृहीतं खलु। तर्हि मया पूर्वं यदि उत्तरपदादिः इत्यतः उत्तरपदम् इति यदि उक्तं स्यात् तर्हि तत् परिष्करणीयं, प्रायः नोक्तमिति चिन्तयामि। सूत्रे एव अस्ति खलु उत्तरपदे न उत्तरपदे इति। तर्हि किमुच्यते मूले? उत्तरपदग्रहणम् अनुदात्तौ इत्युत्तरपदविशेषणम्, एवं खलु। नाम सूत्रे उत्तरपदे यदनन्तरम् अनुदात्तौ इति यदुक्तं तस्य विशेषणं, नाम अनुदात्तादौ उत्तरपदे, अनुदात्तादौ इति उत्तरपदविशेषणं यथा स्यात्, द्वन्द्वविशेषणं मा भूत्। द्वन्द्वस्य विशेषणं तु इदं न भवति। किम्? उत्तरपदे द्वन्द्वे इति तु न भवति, परन्तु द्वन्द्वे अनुदात्तादिः यत् उत्तरपदं तादृशं परतः अपेक्षितं, तत्रापि पृथिव्यादिवर्जितम् इति अनुदात्तादौ इत्येतस्य एव विशेषणं तदिति भावः। अग्रे च कथयति, व्याख्यातारमपि पश्यामः, ततः पूर्वं सामान्येन मूलस्य चर्चां कृत्वा गच्छामः। किं कथयति? अनुदात्तादाविति विधिप्रतिषेधयोः विषयविभागार्थम्, एवं खलु। नाम प्रकृते अनुदात्तौ, नाम प्रकृतसूत्रे अनुदात्तौ इति यत् पदं वर्तते तत् विधेः अपि च प्रतिषेधस्य विषयविभागार्थं कृतं वर्तते। सम्यक्। विधिः नाम देवताद्वन्द्वे च इति विधिः वर्तते, तस्य प्रतिषेधः निषेधः नोत्तरपदे अनुदात्तादौ इत्यादि सूत्रं वर्तते। सम्यक् इति स्पष्टतार्थम् एतद् विषयम् उक्तवान्। अत्र व्याख्याता किं कथयन्नस्ति इति पश्यामः। कथयति अन्यथा, अन्यस्मिन्, नाम प्रथमा पङ्क्तिः अस्ति खलु, तां प्रथमां पङ्क्तिम् आदाय कथयति। अन्यथा अस्मिन् प्रकरणे द्वन्द्वः सप्तम्या निर्दिष्टः नोत्तरपदं तत्रानुदात्तादाविति सप्तम्यन्तं द्वन्द्वस्य विशेषणं स्यात्। ततश्चन्द्रासूर्यौ इत्यादौ प्रतिषेधः स्यात्। चन्द्रशब्दः रगन्तत्वात् अन्तोदात्तः, सूर्यशब्दः राजसूयसूर्येति यदन्तत्वात् यतो नामः इत्याद्युदात्तः, एवं खलु। उत्तरपदग्रहणे तस्यैव श्रुतत्वात् श्रुतस्य अनुदात्तादौ इति विशेषणं भवति इति। एषा व्याख्यातुः पङ्क्तिः इत्थम् अवगन्तव्या। अन्यथा अस्मिन् प्रकरणे द्वन्द्वः सप्तम्या निर्दिष्टः। सम्यक्। अर्धविरामः। ततः एकक्षणं, द्वन्द्वः सप्तम्या निर्दिष्टः, अर्धविरामः। नोत्तरपदं, नाम नोत्तरपदं तत्र सप्तम्या न निर्दिश्यते, ततः अनन्तरं पुनः अर्धविरामः स्थापनीयः। तत्र अनुदात्तादाविति, खलु, तत्र किं वदति? तत्र अनुदात्तादाविति सप्तम्यन्तं द्वन्द्वस्य विशेषणं स्यात्। अनुदात्तादौ द्वन्द्वे, अन्यस्मिन् प्रकरणे द्वन्द्वः, अन्यत्र प्रकरणं सप्तमी सम्बद्धं, द्वन्द्वः सप्तम्या यत्र निर्दिष्टः वर्तते तत्र अग्रे अनापत्तिः स्यात् इति भावः, अनिष्टापत्तिः स्यात् इति भावः। कथयति? सप्तम्यन्तं द्वन्द्वस्य स्यात्, एवं खलु। ततश्च, अत्रापि जागरूकाः भवन्तु, पाठः लुप्तः अस्ति, अतः अन्यत्र पाठं दृष्ट्वा वदन्नस्मि अहं। ततश्च इन्द्रासूर्यौ इत्यादौ प्रतिषेधः स्यात् इति पङ्क्तिः अत्र योजनीया। सम्यक्। तदनन्तरम् अग्रिमा पङ्क्तिः अस्ति। सूर्यशब्दः राजसूर्येति यदन्तत्वात् यतो नावः इत्याद्युदात्तः। सम्यक्। उत्तरपदग्रहणे तस्यैव श्रुतस्य अनुदात्तादौ इत्येतद् विशेषणं भवति, एवं खलु। अतः प्रकृते उत्तरपदग्रहणम् इति नाम किमिति, अनुदात्तादौ इत्येतस्य न, एतावता अस्माभिः किं विचारितम्? उत्तरपदग्रहणम् इति इत्येतस्य अपेक्षा अस्ति इति उच्यते। अयं समग्रः विषयः तत्र नाम विस्तरेण बोधितः ग्रन्थकारेण नाम व्याख्यात्रा। एतत् अग्रे नाम यत्र द्वन्द्वः सप्तम्या निर्दिष्टः वर्तते तादृशसन्दर्भे कदाचित् प्रयोजनाय स्यात्। पश्यामः। सद्यः पठितं, यावत् शक्यम् अवगन्तुं यत्नः कृतः, पूर्णतया अवगतं चेत् तर्हि सम्यक्, अन्यथा अग्रे प्रयत्नं करिष्यामः।
अग्रे मूले उक्तं खलु किम् अनुदात्तादाविति कथयति विधिप्रतिषेधयोरित्यादि कथयति। अन्यथा विधिप्रतिषेधयोः समानविषयत्वाद् विकल्पः प्रसज्येत इह पृथिव्यादिप्रतिषेधो ज्ञापयति स्वरविधौ व्यञ्जनम् अविद्यमानवदिति। तेन अग्निमीळे इत्यादौ स्वरितः सिद्ध्यति। तत्तु पूर्वमपि नाम यतो नावः अनावः इति निषेधादपि ज्ञापितं खलु। एतादृशानि बहूनि पदानि तत्र वर्तन्ते एवं खलु। तद् नागेशः अपि कथयति अयमेव पृथिव्यादिपर्युदासः ज्ञापयति स्वरोद्देश्यके विधौ व्यञ्जनम् अविद्यमानवत् इति। तेन अग्निमीळे इत्यादौ उदात्तादनुदात्तस्येत् स्वरितः सिद्ध्यति एवं खलु। यतो नावः इत्यत्रापि अयं सिद्धान्तः ज्ञापितः इति अहं स्मरन्नस्मि, भवन्तः अपि श्रोतारः तत् स्मरेयुः इति भावयामि। एवं किल इति अयमस्ति अत्र विशेषः। अग्रिमं सूत्रं तु अधिकारसूत्रमस्ति। तत्र व्याख्याता न किमपि कथयति, वयं पठामः। सूत्रं वर्तते अन्तः इति। अन्तः इति सूत्रे एकमेव पदं भवति। प्रथमा विभक्तेः एकवचनान्तम् इदं पदं भवति। तत्र कथयति अधिकारोऽयम् इति अधिकारः वर्तते। अयमधिकारः षष्ठाध्यायस्य द्वितीयपादस्य समाप्तिं यावत् गच्छति। सम्यक् तद् उत्तरोत्तरं ज्ञास्यते। सम्यक् सूत्रम् अग्रिमं प्रति व्याख्याता इङ्गितं करोति। कथयति थाथ मूले पश्यामश्चेत् थाथ घञ्क्ताजवित्रकाणाम् इति भवति सूत्रम्। सम्यक् सूत्रे एकमेव पदं भवति, तच्च षष्ठीविभक्तेः बहुवचनान्तं भवति। तत्र विग्रहः ज्ञेयः। थश्च अथ च घञ्च क्तश्च अच्च च अप् च इत्र च इत्रश्च इत्यपि वक्तुं शक्यते। कश्च थाथ घञ्ताजवित्रकाः इतरेतरयोगद्वन्द्वः भवति। तेषां थाथ घञ्ताजवित्रकाणाम् इति षष्ठीविभक्तेः बहुवचनान्तता अत्र अवगन्तव्या। सम्यक् गतिकारकोपपदात् कृत् इत्यतः गतिकारकोपपदात् इति अनुवर्तते। ततश्च अन्तः इति अधिकारः आरब्धः एव वर्तते। आदुर्दात्तः इत्यतः उदात्तः इत्यनुवर्तते। अपि च उत्तरपदादिः इत्यतः विभक्तिविपरिणामेन उत्तरपदस्य इति चापि अनुवर्तते। सम्यक् इति चिन्तयामि। सूत्रार्थः द्रष्टव्यः। किं कथयति? थ अथ घञ् क्त अच् अप् इत्र क कति सन्ति? 8 सन्ति। एतदन्तानां गतिकारकोपपदात् परेषां नाम एते कस्मात् परतः अपेक्षिताः? गतिसंज्ञकात् वा कारकसंज्ञकात् परः वा बोधसंज्ञकात् परः वा गतिकारकोपपदात् परेषाम् अन्तः उदात्तः। अन्ते विद्यमानः यः स्वरः भवति सः उदात्तो भवति इति भावः। सम्यक् पूर्वं विभिन्नप्रकरणे क्षन्तव्य सत्यं प्रकरणान्तरे अपि कदाचित् विभिन्नेषु सूत्रेषु अस्मिन्नेव प्रकरणे चेत् विभिन्नेषु सूत्रेषु क्वचित् प्राप्तिव्याजेन वा बाध्यबाधकभावव्याजेन वा अस्य सूत्रस्य अस्माभिः स्मरणं कृतं। पूर्वं सामान्येन सूत्रार्थो विचर्चितः आसीत्, परन्तु विशेषेण अधुना वयं पठन्तः स्मः। सम्यक् तर्हि प्रकृते ते प्रत्ययाः सन्ति थ अथ घञ् क्तः। अतः एतेषां विषये नाम क्रमशः एकैकमादाय अधुना उदाहरणानि पश्यामः। तत्र प्रभृतस्यायोः इत्यस्ति। व्याख्याता कथयति हनिकुषि न किं कथयति? प्रभृतस्येति हनिकुषि निरमिकाशिभ्यः क्थन् अवेभ्रियः इति। क्थन् नाम हनिकुषि इत्यादि सूत्रात् क्थन् अवेभ्रियः इत्यत्र अनुवर्तते। अवेभ्रियः नाम अवपूर्वकात् किमस्ति?
प्रभृतस्य अस्तु तर्हि अवेभ्रियः इति क्थन् नित्स्वरेण आद्युदात्ते प्राप्ते तर्हि प्रकृते वस्तुतः अवेभ्रियः इत्यनेन बहुलग्रहणसामर्थ्यात् प्र इति उपपदे सति क्थन् इति प्रत्ययः भवति भृधातोः बहुलग्रहणसामर्थ्यात् वक्तव्यं प्रभृथ क्थनः थ इति अवशिष्यते सम्यक् कथयति किं नित्वात् आद्युदात्ते प्राप्ते न भृत इत्यस्य आद्युदात्तता भवति परन्तु प्राप्ते प्रकृतसूत्रेण तत्र अन्तोदात्तता भवति इति वा न वा अनुदात्ते प्राप्ते ततः वाक्यपूर्तिः खलु कर्तव्या अथवा अध्याहारद्वारा एव अत्र वाक्यपूर्तिः अस्माभिः कर्तव्या नाम अनुदात्ते प्राप्ते प्रकृतसूत्रेण केन सूत्रेण तत्र थाथ घञ्तादिवितर्काणां थ क्थन् क्थनः यः थ अवशिष्टः सः अत्र थ इत्यनेन अवगन्तव्यः सम्यक् ततः अग्रिमम् उदाहरणं भवति आवसथः अथ इति प्रत्ययान्तस्य इदम् उदाहरणं भवति व्याख्याता कथयति आवसथ इति उपसर्गे वसेः इति इत्यथ प्रत्ययान्तः सम्यक् खलु आङ् इति उपसर्गपूर्वकात् वसधातोः अथ प्रत्यय आवसथ इति जायते सम्यक् एवं खलु अतः प्रकृते अपि वस्तुतः अथ इति प्रत्ययः खलु प्रत्ययः परश्च आद्युदात्तश्च एवं चेत् वसथ इति शब्दस्य मध्योदात्तता प्राप्ता भवति इति चिन्तयामि तन्न भवति परन्तु प्रकृते थातघञ्तादिवितर्काणाम् इत्यनेन अन्तः उदात्तः भवति ततः अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः भवति अन्यस्वराः अनुदात्ताः सम्पद्यन्ते इति प्रकृतसूत्रस्य नाम अथ प्रत्ययान्तस्य इदम् उदाहरणं भवति सम्यक् ततः व्याख्याताग्रे किं कथयति पूरुष्टुत अस्तु परन्तु ततः पूर्वं घञ् घञ् था अथ घञ् घञः मूले कथयति घञ् अर्थात् घञमादाय उदाहरणं वदामि इति प्रभेदः सम्यक् तर्हि प्रकृते प्र उपसर्गपूर्वकात् न प्र इति सत्यं पूर्वपदं भवति तदा भिद् धातोः घञन्तः शब्दः भेद इति सम्पद्यते सम्यक् गतिसमासः अत्र भवितुमर्हति भवति पुगन्तलघूतस्य चित्तेन गुणः क्रियते ततः घञ् इति ङित् वर्तते खलु ङ इत्यादिर्नित्यमित्यनेन आद्युदात्तता प्राप्ता भेदशब्दस्य परन्तु प्रकृतधातघञ्तादिवितर्काणाम् इत्यनेन अन्तोदात्ततैव भवति इति भावः ततः दकारात् परतः अकारः यः सः उदात्तः भवति ततः अनुदात्तं पदमेकवर्जमित्यनेन शेषनिघातः भवति इति भावः अग्रिमम् उदाहरणमपि न स्पृशन्नस्ति व्याख्याता वयं पश्यामः अथवा स्पृशति किं पूरुष्टुत इति मूले पश्यामश्चेत् धर्ता आदौ ततः पूर्वं किं कथ्यते क्ता नाम क्तप्रत्ययमादाय उदाहरणं वदामि अथवा उदाहरणम् उच्यते इत्यर्थः धर्ता वज्री पूरुष्टुतः इति अस्ति अग्रिमम् उदाहरणम् अस्य विग्रहः अपि उक्तः अस्ति मूले पूरुषु बहुप्रदेशेषु पूरुशब्दः प्रदेशवाचकः उकारान्तः इति भाति स्तुतः इति विग्रहः तर्हि पुरु इति उपपदे सति ष्टूञ स्तुतौ इति धातोः क्तप्रत्ययः कर्मणि क्तप्रत्ययः एवं खलु कथयति व्याख्याता कर्मणि क्तः पुरुष्विति तृतीया तृतीया तत्पुरुषे तु पुरुषु इति तृतीया कथं भवति तृतीया कर्मणि इति सूत्रेण कर्मणि क्तान्ते उत्तरपदे तृतीयान्तस्य पूर्वपदस्य प्रतिस्वरः स्यात् इति भावः इति अस्तु तत्र स्तुत इति क्तान्ततां भजते खलु व्याख्यातुः विचारमपि पश्यामः परन्तु स्तुत इति क्तान्ततां भजते प्रत्ययः सः कित् च वर्तते अतः कित्वात् कितः इति अन्तोदात्तता प्राप्ता भवेत् खलु तथापि प्रकृते प्रकृतसूत्रेण धातघञ्तादिवितर्काणाम्
एतदन्तानां गतिकारकोपदात् परेषां प्रकृते पूर्व इति कारकवाचित्वं भजते खलु। अतः स्तुत इत्येतस्य किमुक्तं गतिकारोपदात् परेषाम् अन्तः उदात्तः, अतः अन्तोदात्तता भवति, ततः शेषनिघातः च जायते खलु। पुरुष्टुत पुरुस्तुत तदेव षत्वं भवति, ततः ष्टुत्वं भवति, पुरुष्टुत इति सिद्ध्यति। व्याख्यातारं पुनः पश्यामः। तत्र पुरुष्विति इति अस्ति खलु, तत् स्थूलत्वेन अवगन्तव्यं, तत्र मूलं प्रति इङ्गितं तद् वर्तते। अतः तथा बुद्धिं कृत्वा वाक्यं पठामः चेत् अवगमनं भवति। पुरुष्विति इति उक्त्वा ततः कथयति, मूले उक्तं खलु पुरुषु बहुषु पदेषु स्तुतः इति विग्रहः। अस्तु, कथयति तृतीया तत्पुरुषे तु पूर्णा स्तुतः इति यदि कुर्मः, तृतीया तत्पुरुषं कुर्मः, तदा तु तृतीया कर्मणि इति सूत्रेण कर्मणि कृतान्ते उत्तरपदे तृतीयान्तस्य पूर्वपदस्य प्रकृतिस्वरः स्यात् इति भावः, परन्तु सः न भवति, थाथादिस्वर एव भवति इति भावः। अन्तोदात्तता एव प्रकृते भवति इति भावः। सम्यक्। था अथ घञ्क्त अच् अच् इत्यस्ति अग्रिमः विषयः। तत्सम्बद्धम् उदाहरणं किमस्ति? प्रक्षयः इति। तत्र व्याख्याता कथयति प्रक्षय इति। प्रपूर्वकात् क्षि धातोः एरच् इत्यनेन अच् प्रत्ययः भवति। व्याख्याता कथयति एरच्। तर्हि अत्रापि गतिसंज्ञकात् प्र एतस्मात् परतः क्षय इति अस्ति। सम्यक् कथयति न च क्षयशब्दस्य अच् प्रत्ययान्तत्वात् कृदुत्तरपदप्रकृतिस्वरेणैव अन्तोदात्तत्वं सिद्धमिति वाच्यं। कुतः? क्षयो निवासेति क्षयशब्दस्य आद्युदात्तत्वात्। सम्यक्। अतः प्रकृते अच् इत्येतस्य अपेक्षा अस्ति। अन्यत्रापि अच् प्रत्ययान्तानि अत्र उदाहरणानि भवितुम् अर्हेयुः, द्रष्टव्यम्। एवं खलु। थ अथ घञ्क्त अच् अप् प्रत्ययान्तस्य उदाहरणं कथयति किं? प्रलवः। आदौ कथयति अप् नाम अपमादाय उदाहरणं वदामि इति। प्रलवः। सम्यक् कथयति रुदोरपु नाम प्र इति पूर्वं भवति, लु इति धातोः नाम प्र इति उपपदे लु इति धातोः रुदोरप् इत्यनेन अपप्रत्ययः भवति। ततः धातोः गुणः अवादेशः प्रलव अप्रलव। ततः प्रकृते प्रलव इति नाम तदेव अप् इति पित् खलु, अतः अनुदात्तो सुप्पितो इति अनुदात्तता प्राप्ता भवति। परन्तु प्रकृतसूत्रेण थाथ घञ्क्तादिवितर्काणाम् इत्यनेन अन्तोदात्ततैव भवति इति भावः। एवं खलु। अन्तः उदात्तः स्यात्। ततः शेषनिघातः यथा यथम् अत्र अवगन्तव्यः। इत्र अर्थात् तत्र इत्र इति प्रत्ययः खलु सूत्रे पठितः। जबित्रकाणाम् अजबित्रकाणां तर्हि इत्र इत्यनेन इत्यस्य उदाहरणमुच्यते इति शेषः। प्रलवित्रं कथयति अर्ति लू धू सु खनसहचर इत्रः इत्यनेन इत्रप्रत्ययः भवति। प्रत्ययः परश्चाद्युदात्तः। तर्हि पवित्र नाम लू धातोः इत्र विहितश्चेत् तर्हि मध्योदात्तता प्राप्ता भवति खलु। परन्तु तथा न। प्रकृतसूत्रेण प्रकृते थाथ घञ्क्तादिवितर्काणाम् इत्यनेन तत्र अन्तोदात्तता भवति। त्र इत्यत्र विद्यमानः अकारः उदात्तः भवति। ततः पूर्ववर्तिनः सर्वेपि अचः प्रकृते अनुदात्तं पदमेकव्रजम् इत्यनेन शेषनिघातत्वं प्राप्नुवन्ति इत्यर्थः। सम्यक्। प्रलवित्रम् इदानीम् अग्रे प्रलवित्रकाणां क इति प्रत्ययः अन्त्यः वर्तते खलु। तत्र उदाहरीते क नाम क इति प्रत्ययमादाय उदाहरणमुच्यते। गोवृषः। गोवृष इति गां वर्षते इति वा वर्षति इति वा वर्षति इत्येव अस्ति। गां वर्षति इति विग्रहः। इकारः योजनीयः। भवतां पुस्तके यदि पाठः सम्यक् तर्हि क्लेशो नास्ति। कथयति वृषुसेजने वृषादीनाञ्च इत्याद्युदात्तोऽयं खलु। कः? वृषशब्दः। मूले कथयति मूलविभुजादित्वात् कः नाम कप्रत्ययः अत्र भवति इति भावः। अतः प्रकृते आद्युदात्तता प्राप्ता, परन्तु प्रकृतसूत्रेण थाथ घञ्क्तादिवितर्काणाम् इत्यनेन अन्तोदात्ततैव भवति गोवृष इति शब्दे। ततः ष इत्यत्र विद्यमानः यः अकारः सः उदात्तः भवति। ततः
अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः च तत्र भवति। सम्यक्। अग्रे किं कथयति? सुस्तुतमिति मूले आम् गतिकारकोपपदादित्येव सुस्तुतं भवता इत्येव सुस्तुतं भवता नाम इत्येव एतदनन्तरम् अर्धविरामो वा स्पष्टता यै स्थापनीयः। तर्हि नाम गतिकारोपपदादिति अनुवृत्त्या स्वीक्रियते, अतः सर्वस्मिन्नपि उदाहरणे पूर्वपदं गतिकारकोपपदात् नाम गतिसंज्ञकं वा कारकसंज्ञकं वा उपपदसंज्ञकं वा अपेक्षितमेव इति भावः। एवं खलु? अन्यथा तत्र अन्यथा न भवति। तर्हि सुस्तुतम् इत्यत्र किं सु इत्येतस्य गतिसंज्ञा नास्ति वा इति चेत् कथयति सुः पूजायाम् इति कर्म प्रवचनीयः। अव्ययपूर्वपदप्रकृतिस्वर एव इति भावः। अतः प्रकृते अव्ययपूर्वप्रकृतिस्वरता एव भवति। तत्पुरुषे तृतीया इत्यादि सूत्रद्वारा पूर्वपदप्रकृतिस्वरः एव भवति इति भावः इति एतावान् विशेषः प्रकृतसूत्रे भवति। अग्रिमं सूत्रमधुना पश्यामः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति। सूप मूले पश्यामश्चेत् सूत्रं भवति सूपमानात् क्तः इति भवति सूत्रम्। अस्य सूत्रस्य पदच्छेदः द्रष्टव्यः। सूपमानात् इति पञ्चमी विभक्तेः एकवचनान्तं पदं भवति। क्तः इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति। तत्र सु च उपमानञ्च अनयोः समाहारः भवति। उत्तरपदादिः इत्यतः उत्तरपदमित्यनुवर्तते। अन्तः इति अधिकारः अस्ति एव। आदिरुदात्तः इत्यतः उदात्तः इति च अनुवर्तते। सूत्रार्थः द्रष्टव्यः। सोः उपमानाच्च परं सु इति यः शब्दः तस्मात् उपमानवाचकः यः शब्दः वर्तते तस्माच्च परं क्तान्तम् अन्तोदात्तं यत् क्तान्तं भवति तद् अन्तोदात्तं भवति इति भावः। सम्यक् इति तदा पूर्वपदे सति क्तान्तस्य अन्तोदात्तस्य उदाहरणमुच्यते। मूले पश्यन्तु। व्याख्याता इङ्गितं करोति सुकृतस्य इति। मूले पश्यामश्चेत् ऋतस्य योनौ सुकृतस्य इति भवति। तर्हि अत्र पूर्वपदं सु उत्तरपदं कृत इति वर्तते। क्तान्तता तस्य वर्तते। कथयति गतिरनन्तरः इति प्राप्ते। पूर्वं पठितं खलु कर्मार्थे क्तान्ते परे अव्यवहितः गतिः प्रकृत्या तत् प्राप्तं परन्तु तन्न भवति अपि तु प्रकृते अन्तोदात्तता एव भवति। अतः सुकृत इत्यत्र तकारात् परतः यः कारः सः उदात्तः भवति ततः अनुदात्तविधानम् अपि अत्र द्रष्टव्यम्। अपि च सुकृतस्य इति णस् इति वर्तते खलु तस्य स्य इति आदेशः जातः वर्तते। तस्य अनुदात्तौ सुप्पितौ इत्यनेन अनुदात्तता भवति। अतः उदात्तादनुदात्तस्य स्वरितः इति विधिरपि अत्र द्रष्टव्यः। सम्यक्। इदानीं शशप्लुतः नाम उपमानवाचकात् परतः क्तान्तस्य अन्तोदात्ततायाः इदमुदाहरणं किं कथयति? शशप्लुतमिति शश इव प्लुतमिति विग्रहः तृतीयाकर्मणि प्राप्तं। तत्र कर्मवाचके क्तान्ते परे तृतीयान्तं प्रकृत्या भवति इति पठितं खलु पूर्वं। त्वोतासः रुद्रहतः इत्यादीनि उदाहरणानि। अतः तत् प्राप्तं परन्तु तन्न भवति। नाम तृतीयान्तं प्रकृत्या भवति इति यदुक्तं तन्न भवति परन्तु प्रकृते अन्तोदात्ततैव भवति। अतः प्लुत इत्यत्र तकारात् परतः कारः उदात्तः ततः शेषनिघातः उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानं च अत्र भवति इति विशेषः। समीचीनं। ततः अग्रे कथयति व्याख्याता उपहूत इति। तत्तु अग्रिमसूत्रस्य उदाहरणं भवति। तदुदाहरणं किञ्च अग्रिमं सूत्रं सूपमानात् कृतः इति वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम्। एवञ्च अद्यतनपाठः
अत्रैव उपसंहृतः भवति। अस्माकं क्रमे समासस्वरप्रकरणस्य अयं 20तमः पाठः सम्पन्नः। अग्रिमपाठे अग्रिमं सूत्रमादाय वयं पुनः उपस्थिताः भविष्यामः। सर्वेभ्यः अद्य विशिष्य दीपावलीपर्वणः शुभकामनाः, हार्दाः शुभकामनाः। तत्र 2023 वर्षस्य अक्टोबर् मासस्य अयं 24 दिनाङ्कः वर्तते। 3:09 अधुना जातं वर्तते। अतः अस्मिन् समये अहं सर्वेभ्यः अपि श्रोतृभ्यः भवद्भ्यः हृदयेन दीपावलीपर्वणः शुभकामनाः वदामि। तत्र शास्त्रप्रकाशमयः दीपः सर्वेषाम् अन्तःकरणे प्रज्वलितः भवतु इति सम्प्रार्थ्य इहैव विरमामि। नमो नमः।